ॐ ॐ ॐ श्रीगुरुभ्यो नमः। नारायणीयं सेकेंड दशकं फिफ्थ श्लोकम्। लक्ष्मीः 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 तावक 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 लक्ष्मीस्तावक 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 रामणीयकहृता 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 एव इयम् एव इयम् एव इयं रामणीयकहृतैवेयम् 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 परेषु अस्थिर इति परेषु अस्थिर इति परेषु अस्थिर इति परेष्वस्थिरेति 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 लक्ष्मीस्तावक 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 रामणीयकहृतैवेयम् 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 परेष्वस्थिरेति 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 लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति अस्मिन् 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 अन्यत् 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 अपि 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 अस्मिन् अन्यदपि अस्मिन् अन्यदपि अस्मिन् अन्यदपि प्रमाणम् अधुना प्रमाणम् अधुना प्रमाणम् अधुना प्रमाणमधुना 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 वक्ष्यामि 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 लक्ष्मीपते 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 अस्मिन् अन्यदपि अस्मिन् अन्यदपि अस्मिन् अन्यदपि प्रमाणमधुना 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 वक्ष्यामि लक्ष्मीपते वक्ष्यामि लक्ष्मीपते अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते लक्ष्मीस्तावक रामणीयकहृतैवेयम् परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना
वक्ष्यामि लक्ष्मीपते। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति। अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वत् ध्यानगुण अनुकीर्तन ये त्वत् ध्यानगुण अनुकीर्तन ये त्वत् ध्यानगुण अनुकीर्तन ये त्वत् ध्यानगुण अनुकीर्तन रस आस्था रसास्ता ये त्वत् ध्यानगुण अनुकीर्तन रसास्ता ये त्वत् ध्यानगुण अनुकीर्तन रसास्ता ये त्वत् ध्यानगुण अनुकीर्तन रसास्था हि भक्तजनाः ये त्वत् ध्यानगुण अनुकीर्तन रसास्था हि भक्तजनाः ये त्वत् ध्यानगुण अनुकीर्तन रसास्था हि भक्तजनाः ये त्वत् ध्यानगुणानुकीर्तन रसास्था हि भक्ताजनाः ये त्वत् ध्यानगुणानुकीर्तन रसास्था हि भक्ताजनाः ये त्वत् ध्यानगुणानुकीर्तन रसासक्ता हि भक्ताजनाः तेषु एषा तेष्वेषा वसति स्थिरैव तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्त आदरा दयित प्रस्ताव दत्तादरा तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा ये त्वत् ध्यानगुणानुकीर्तन रसास्ता हि भक्ताजनाः ये त्वत् ध्यानगुणानुकीर्तन रसास्ता हि भक्ताजनाः ये त्वत् ध्यानगुणानुकीर्तन रसास्ता हि भक्ताजनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा ये त्वत् ध्यानगुणानुकीर्तन रसासक्ता हि भक्ताजनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा ये त्वत् ध्यानगुणानुकीर्तन रसास्ता हि भक्ताजनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा
लक्ष्मीस्थावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। लक्ष्मीस्तावकरामणीयकहृतेवेयं परेष्वस्थिरेति अस्मिन् अन्यतापि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसास्का हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति स्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं
प्रकृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्तावदक्सादरा